सूर्यमण्डलस्रोत नमः सवित्रे जगदेक चक्षुषे जगत्प्रसूति स्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शङ्करात्मन नमोऽस्तु सूर्याय सहस्ररश्मय सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवावभागिने सहस्रसङ्ख्याय युगधारिणे नमः यनमण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मं तत्सवितुर्वरेण्यम् यन्मण्डलं देवगणः सुपूजितं विप्रोः स्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मं तत्सवितुर्वरेण्यम् यन्मण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमयदिव्यरूपं पुनातु मं तत्सवितुर्वरेण्यम् यन्मण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत् सर्वपापक्षयकारणं च पुनातु मं तत्सवितुर्वरेण्यम् यन्मण्डलं व्याधिविनाशदक्षं यद्युग्यजुःसामसु सम्प्रगीतं प्रकाशितं येन च भूर्भुवः सः पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यद्योगिनो योगजुषां च सङ्घः पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिमतर्यलोके यत् कालकालात्मनादिरूपं पुनातु मं तत्सवितुर्वरेण्यम् यन्मण्डलं विष्णुचतुर्मुखाख्यं यदक्षयं पापहरं जनानां यत् कालकल्पक्षयकारणं च पुनातु मं तत्सवितुर्वरेण्यम् यन्मण्डलं विश्वसिजं प्रसिद्धमुत्पत्तिरक्षाप्रलयप्रगल्भं यस्मिन् जगत् संहरतेऽखिलं च पुनातु मं तत्सवितुर्वरेण्यम् यन्मण्डलं सर्वगतस्य विष्णोरात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरयोगपथानुगम्यं पुनातु मं तत्सवितुर्वरेण्यम् यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यन्मण्डलं वेदविदः स्मरन्ति पुनातु मं तत्सवितुर्वरेण्यम् यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मं तत्सवितुर्वरेण्यम् सूर्यमण्डलसुस्रोतं यः पठेत् सत्तं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते
इति श्रीभविष्योत्तरपुराणे श्रीकृष्णार्जुनसंवादे सूर्यमण्डलस्तोत्रं सम्पूर्णम्।